श्रीगणेशाय नमः। अथ श्री शनैश्चर माला मन्त्रः। ॐ अस्य श्री शनैश्चर माला मन्त्रस्य काश्यप ऋषिः अनुष्टुप् शनैश्चरो देवता शं बीजं निं शक्तिः मम कीलकं समस्त पीडा परिहारार्थे शनैश्चर प्रसाद सिद्ध्यर्थे जपे विनियोगः। करन्यासः शनैश्चराय अंगुष्ठाभ्यां नमः। कृष्णवर्णाय तर्जनीभ्यां नमः। सूर्यपुत्राय मध्यमाभ्यां नमः। मन्दगतये अनामिकाभ्यां नमः। गृध्रवाहनाय कनिष्ठिकाभ्यां नमः। पंगुपादाय करतल करपृष्ठाभ्यां नमः। अंगन्यासः शनैश्चराय हृदयाय नमः। कृष्णवर्णाय शिरसे स्वाहा। सूर्यपुत्राय शिखायै वषट्। मन्दगतये कवचाय होम। गृध्रवाहनाय नेत्रत्रयाय वषट्। पंगुपादाय अस्त्राय फट्। ध्यानम् दोर्भिर्धनुर्दविशिखचर्मधरं त्रिशूलं भास्वत्किरीटमुकुटोज्ज्वलितेन्द्रनीलम् नीलातपत्रकुसुमादिसुगन्धभूषं देवं भजे रविसुतं प्रणतोऽस्मि नित्यम्। ॐ नमो भगवते शनैश्चराय मन्दगतये सूर्यपुत्राय महाकालाग्नि सदृशाय कृशदेहाय गृध्रासनाय नीलरूपाय चतुर्भुजाय त्रिनेत्राय नीलांबरधराय नीलमाला विभूषिताय धनुराकारमण्डले प्रतिष्ठिताय काश्यप गोत्रात्मजाय माणिक्यमुक्ताभरणाय छायापुत्राय सकलमहारौद्राय सकलजगद्भयङ्कराय पंगुपादाय क्रूररूपाय देवासुरभयङ्कराय सौरये कृष्णवर्णाय स्थूलरोमाय अधोमुखाय नीलभद्रासनाय नीलवर्णरथारूढाय त्रिशूलधराय सर्वजनभयङ्कराय मंदाय दं शं नं मं हुं रक्ष रक्ष मम शत्रून् नाशय नाशय सर्वपीडानाशय नाशय विषमस्थ शनैश्चरान् सुप्रीणय सुप्रीणय सर्वज्वरान् शमय शमय समस्तव्याधीन् मोचय मोचय मां रक्ष रक्ष समस्तदुष्टग्रहान् भक्षय भक्षय भ्रामय भ्रामय त्रासय त्रासय बन्धय बन्धय उन्मादयोन्मादय दीपय दीपय तापय तापय सर्वविघ्नान् छिन्धि छिन्धि डाकिनी शाकिनी भूतवेताल यक्ष रक्षो गन्धर्वग्रहान् ग्रासय ग्रासय भक्षय भक्षय दह दह पच पच हन हन विदारय विदारय। ॐ शं नं मं ह्रां फं हुं शनैश्चराय नीलाभ्रवर्णाय नीलमेखलये सौरये नमः। शनैश्चराय नमः। अथ श्री राहु स्तोत्र। ॐ अस्य श्री राहुस्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुपच्छन्दः राहुर्देवता राहुप्रसाद सिद्ध्यर्थे जपे विनियोगः। काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली
भुजङ्गे सस्तीक्ष्णदंष्ट्रः क्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो नियतः पठेत् जप्त्वा तु प्रतिमां रम्यां सीसजां माशसुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दूर्वाण्याज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावद् अष्टोत्तरं शतं हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकं सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहो करालवदनं रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिन्वरदायक गरलातिगरालास्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्नो जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरतिप्रसन्नाः राहवे नमः। अथ केतु स्तोत्रम्। ओम अस्य श्री केतुस्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुपच्छन्दः केतुरदेवता केतुप्रसाद सिद्ध्यर्थे जपे विनियोगः। गौतम उवाच मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्याद् गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूरः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुख्यधान्ये विलिखेत् षट्कोणं मण्डलं शुभं पद्मष्टदलं तत्र विलिखेच्च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्
केतवे नमः। अथ नवग्रह कवचम्। ब्रह्मोवाच शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद् यस्तु भक्त्या स प्रयतः सुधीः स चिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारयेत् नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बाह्वपत्या जीववत्सा कवचस्य प्रसादतः। श्री नवग्रह देवार्पणमस्तु। अथ श्री शनैश्चर माला मंत्रः। ओम अस्य श्री शनैश्चर माला मंत्रस्य काश्यप ऋषिः अनुष्टुप् छन्दः। शनैश्चरो देवता शं बीजं निं शक्तिः मम कीलकं समस्त पीडा परिहारार्थे शनैश्चर प्रसाद सिद्ध्यर्थे जपे विनियोगः। करन्यासः शनैश्चराय अंगुष्ठाभ्यां नमः कृष्णवर्णाय तर्जनीभ्यां नमः सूर्यपुत्राय मध्यमाभ्यां नमः मंदगतये अनामिकाभ्यां नमः गृध्रवाहनाय कनिष्ठिकाभ्यां नमः पंगुपादाय करतल करपृष्ठाभ्यां नमः अंगन्यासः शनैश्चराय हृदयाय नमः कृष्णवर्णाय शिरसे स्वाहा सूर्यपुत्राय शिखायै वषट् मंदगतये कवचाय होम गृध्रवाहनाय नेत्रत्रयाय वषट् पंगुपादाय अस्त्राय फट्। ध्यानम् दोर्भिर्धनुर्दविशिखचर्मधरं त्रिशूलं भास्वत्किरीटमुकुटोज्ज्वलितेन्द्रनीलं नीलातपत्रकुसुमादिसुगन्धभूषं देवं भजे रविसुतं प्रणतोऽस्मि नित्यम्। ओम नमो भगवते शनैश्चराय मंदगतये सूर्यपुत्राय महाकालाग्नि सदृशाय कृशदेहाय गृध्रासनाय नीलरूपाय चतुर्भुजाय त्रिनेत्राय नीलांबरधराय नीलमाला विभूषिताय धनुराकारमण्डले प्रतिष्ठिताय काश्यप गोत्रात्मजाय माणिक्यमुक्ताभरणाय छायापुत्राय सकलमहारौद्राय सकलजगद्भयङ्कराय पंगुपादाय क्रूररूपाय देवासुरभयङ्कराय सौरये कृष्णवर्णाय स्थूलरोमाय अधोमुखाय नीलभद्रासनाय नीलवर्णरथारूढाय
त्रिशूलधराय सर्वजनभयङ्कराय मन्दाय दं शं नं मं हुं रक्ष रक्ष मम शत्रून् नाशय नाशय सर्वपीडानाशय नाशय विषमस्थ शनैश्चरान् सुप्रीणय सुप्रीणय सर्वज्वरान् शमय शमय समस्तव्याधीन् मोचय मोचय मां रक्ष रक्ष समस्तदुष्टग्रहान् भक्षय भक्षय भ्रामय भ्रामय त्रासय त्रासय बन्धय बन्धय उन्मादयोन्मादय दीपय दीपय तापय तापय सर्वविघ्नान् छिन्धि छिन्धि डाकिनी शाकिनी भूतवेताल यक्ष रक्षो गन्धर्वग्रहान् ग्रासय ग्रासय भक्षय भक्षय दह दह पच पच हन हन विदारय विदारय ॐ शं नं मं ह्रां फं हुं शनैश्चराय नीलाभ्रवर्णाय नीलमेखलये सौरये नमः। शनैश्चराय नमः। अथ श्री राहु स्तोत्र। ॐ अस्य श्री राहुस्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुपच्छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे जपे विनियोगः। काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजङ्गे सस्तीक्ष्णदंष्ट्रः क्रूरकर्माग्रहाधिपः। द्वादशैतानि नामानि नित्यं यो नियतः पठेत् जप्त्वा तु प्रतिमां रम्यां शीसजां माशसुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दूर्वाण्याज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावद् अष्टोत्तरं शतं हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम् सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहो करालवदनं रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिन्वरदायक गरलातिगरालास्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरतिप्रसन्नाः। राहवे नमः। अथ केतु स्तोत्रम्। ॐ अस्य श्री केतुस्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुपच्छन्दः केतुर्देवता केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। गौतम उवाच मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि
स्तोत्रमेतदनुत्तमम् गुह्याद् गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूरः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रम् केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति कुलुख्यधान्ये विलिखित षट्कोणं मण्डलं शुभं पद्मष्टदलं तत्र विलिखित च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत् केतवे नमः। अथ नवग्रह कवचम् ब्रह्मोवाच शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद् यस्तु भक्त्या स प्रयतः सुधीः स चिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बाह्वपत्या जीववत्सा कवचस्य प्रसादतः श्री नवग्रह देवार्पणमस्तु। अथ श्री शनैश्चर माला मंत्रः। ओम अस्य श्री शनैश्चर माला मंत्रस्य काश्यप ऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता शं बीजं निं शक्तिः मम कीलकं समस्त पीडा परिहारार्थे शनैश्चर प्रसाद सिद्ध्यर्थे जपे विनियोगः। करन्यासः शनैश्चराय
अंगुष्ठाभ्यां नमः कृष्णवर्णाय तर्जनीभ्यां नमः सूर्यपुत्राय मध्यमाभ्यां नमः मंदगतये अनामिकाभ्यां नमः गृध्रवाहनाय कनिष्ठिकाभ्यां नमः पंगुपादाय करतल करपृष्ठाभ्यां नमः अंगन्यासः शनैश्चराय हृदयाय नमः कृष्णवर्णाय शिरसे स्वाहा सूर्यपुत्राय शिखायै वषट् मंदगतये कवचाय होम गृध्रवाहनाय नेत्रत्रयाय वषट् पंगुपादाय अस्त्राय फट् ध्यानम् दोर्भिर्धनुर्दविशिखचर्मधरं त्रिशूलम् भास्वत्किरीटमुकुटोज्ज्वलितेन्द्रनीलम् नीलातपत्रकुसुमादिसुगन्धभूषम् देवं भजे रविसुतं प्रणतोऽस्मि नित्यम् ॐ नमो भगवते शनैश्चराय मंदगतये सूर्यपुत्राय महाकालाग्निसदृशाय कृशदेहाय गृध्रासनाय नीलरूपाय चतुर्भुजाय त्रिनेत्राय नीलांबरधराय नीलमालाविभूषिताय धनुराकारमण्डले प्रतिष्ठिताय काश्यप गोत्रात्मजाय माणिक्यमुक्ताभरणाय छायापुत्राय सकलमहारौद्राय सकलजगद्भयङ्कराय पंगुपादाय क्रूररूपाय देवासुरभयङ्कराय सौरये कृष्णवर्णाय स्थूलरोमाय अधोमुखाय नीलभद्रासनाय नीलवर्णरथारूढाय त्रिशूलधराय सर्वजनभयङ्कराय मंदाय दं शं नं मं हुं रक्ष रक्ष मम शत्रून् नाशय नाशय सर्वपीडानाशय नाशय विषमस्थ शनैश्चरान् सुप्रीणय सुप्रीणय सर्वज्वरान् शमय शमय समस्तव्याधीन् मोचय मोचय मां रक्ष रक्ष समस्तदुष्टग्रहान् भक्षय भक्षय भ्रामय भ्रामय त्रासय त्रासय बन्धय बन्धय उन्मादयोन्मादय दीपय दीपय तापय तापय सर्वविघ्नान् छिन्धि छिन्धि डाकिनी साकिनी भूतवेताल यक्ष रक्षो गन्धर्वग्रहान् ग्रासय ग्रासय भक्षय भक्षय दह दह पच पच हन हन विदारय विदारय ॐ शं नं मं ह्रां फं हुं शनैश्चराय नीलाभ्रवर्णाय नीलमेखलये सौरये नमः शनैश्चराय नमः। अथ श्री राहु स्तोत्र। ॐ अस्य श्री राहुस्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुपच्छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे जपे विनियोगः। काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजङ्गे सस्तीक्ष्णदंष्ट्रः क्रूरकर्माग्रहाधिपः। द्वादशैतानि नामानि नित्यं यो नियतः पठेत् जप्त्वा तु प्रतिमां रम्यां शीसजां माशसुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वहनिमादाय दूर्वाण्याज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावद् अष्टोत्तरं शतं। हुत्वैवं भक्तिमान् राहुं
प्रार्थयेत् ग्रहनायकम् सर्वापद्विनिवृत्त्यर्थम् प्राञ्जलिः प्रणतो नरः राहो करालवदनं रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिन्वरदायक गरलातिगरालास्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्नो जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरतिप्रसन्नाः राहवे नमः। अथ केतु स्तोत्रम्। ओम अस्य श्री केतुस्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुपच्छन्दः केतुरदेवता केतुप्रसाद सिद्ध्यर्थे जपे विनियोगः। गौतम उवाच मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्र विशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्याद् गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूरः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रम् केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुख्यधान्ये विलिखेत् षट्कोणं मण्डलं शुभं पद्मष्टदलं तत्र विलिखेच्च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। केतवे नमः। अथ नवग्रह कवचम्। ब्रह्मोवाच शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च
तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद् यस्तु भक्त्या स प्रयतः सुधीः स चिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बाहुवपत्या जीववत्सा कवचस्य प्रसादतः श्री नवग्रह देवार्पणमस्तु। अथ श्री शनैश्चर माला मंत्रः। ओम अस्य श्री शनैश्चर माला मंत्रस्य काश्यप ऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता शं बीजं निं शक्तिः मम कीलकं समस्त पीडा परिहारार्थे शनैश्चर प्रसाद सिद्ध्यर्थे जपे विनियोगः। करन्यासः शनैश्चराय अंगुष्ठाभ्यां नमः कृष्णवर्णाय तर्जनीभ्यां नमः सूर्यपुत्राय मध्यमाभ्यां नमः मंदगतये अनामिकाभ्यां नमः गृध्रवाहनाय कनिष्ठिकाभ्यां नमः पंगुपादाय करतल करपृष्ठाभ्यां नमः अंगन्यासः शनैश्चराय हृदयाय नमः कृष्णवर्णाय शिरसे स्वाहा सूर्यपुत्राय शिखायै वषट् मंदगतये कवचाय होम गृध्रवाहनाय नेत्रत्रयाय वषट् पंगुपादाय अस्त्राय फट्। ध्यानम् दोर्भिर्धनुर्दविशिखचर्मधरं त्रिशूलं भास्वत्किरीटमुकुटोज्ज्वलितेन्द्रनीलं नीलातपत्रकुसुमादिसुगन्धभूषं देवं भजे रविसुतं प्रणतोऽस्मि नित्यम्। ओम नमो भगवते शनैश्चराय मंदगतये सूर्यपुत्राय महाकालाग्नि सदृशाय कृशदेहाय गृध्रासनाय नीलरूपाय चतुर्भुजाय त्रिनेत्राय नीलांबरधराय नीलमाला विभूषिताय धनुराकारमण्डले प्रतिष्ठिताय काश्यप गोत्रात्मजाय माणिक्यमुक्ताभरणाय छायापुत्राय सकलमहारौद्राय सकलजगद्भयङ्कराय पंगुपादाय क्रूररूपाय देवासुरभयङ्कराय सौरये कृष्णवर्णाय स्थूलरोमाय अधोमुखाय नीलभद्रासनाय नीलवर्णरथारूढाय त्रिशूलधराय सर्वजनभयङ्कराय मंदाय दं शं नं मं हुं रक्ष रक्ष मम शत्रून् नाशय नाशय सर्वपीडानाशय नाशय विषमस्थ शनैश्चरान् सुप्रीणय सुप्रीणय सर्वज्वरान् शमय शमय समस्तव्याधीन् मोचय मोचय मां रक्ष रक्ष समस्तदुष्टग्रहान् भक्षय भक्षय भ्रामय भ्रामय त्रासय त्रासय
बन्धय बन्धय उन्मादयोन्मादय दीपय दीपय तापय तापय सर्वविघ्नान् छिन्धि छिन्धि डाकिनी शाकिनी भूतवेताल यक्षरक्षो गन्धर्वग्रहान् ग्रासय ग्रासय भक्षय भक्षय दह दह पच पच हन हन विदारय विदारय ॐ शं नं मं ह्रां फं हुं शनैश्चराय नीलाभ्रवर्णाय नीलमेखलये सौरये नमः। शनैश्चराय नमः। अथ श्री राहु स्तोत्र। ओम अस्य श्री राहु स्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुपच्छन्दः राहुर्देवता राहुप्रसाद सिद्ध्यर्थे जपे विनियोगः। काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजङ्गे सस्तीक्ष्णदंष्ट्रः क्रूरकर्माग्रहाधिपः। द्वादशैतानि नामानि नित्यं यो नियतः पठेत् जप्त्वा तु प्रतिमां रम्यां शीसजां माशसुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वहनिमादाय दूर्वाण्याज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावद् अष्टोत्तरं शतं हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकं सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहो करालवदनं रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिन्वरदायक गरलातिगरालास्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्नो जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरतिप्रसन्नाः। राहवे नमः। अथ केतु स्तोत्रम्। ओम अस्य श्री केतुस्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुपच्छन्दः केतुर्देवता केतुप्रसाद सिद्ध्यर्थे जपे विनियोगः। गौतम उवाच मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्याद् गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः
एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूरः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुख्यधान्ये विलिखेत् षट्कोणं मण्डलं शुभं पद्मष्टदलं तत्र विलिखेच्च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। केतवे नमः। अथ नवग्रह कवचम्। ब्रह्मोवाच शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद् यस्तु भक्त्या स प्रयतः सुधीः स चिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बाहुवपत्या जीववत्सा कवचस्य प्रसादतः। श्री नवग्रह देवार्पणमस्तु। अथ श्री शनैश्चर माला मंत्रः। ओम अस्य श्री शनैश्चर माला मंत्रस्य काश्यप ऋषिः अनुष्टुप् छन्दः। शनैश्चरो देवता शं बीजं निं शक्तिः मम कीलकं समस्त पीडा परिहारार्थे शनैश्चर प्रसाद सिद्ध्यर्थे जपे विनियोगः। करन्यासः शनैश्चराय अंगुष्ठाभ्यां नमः। कृष्णवर्णाय तर्जनीभ्यां नमः। सूर्यपुत्राय मध्यमाभ्यां नमः। मंदगतये अनामिकाभ्यां नमः। गृध्रवाहनाय कनिष्ठिकाभ्यां नमः। पंगुपादाय करतल करपृष्ठाभ्यां नमः। अंगन्यासः शनैश्चराय हृदयाय नमः। कृष्णवर्णाय शिरसे स्वाहा। सूर्यपुत्राय शिखायै वषट्
मन्दगतये कवचाय होम गृध्रवाहनाय नेत्रत्रयाय वौषट् पंगुपादाय अस्त्राय फट् ध्यानम् दोर्भिर्धनुर्दविशिखचर्मधरं त्रिशूलम् भास्वत्किरीटमुकुटोज्ज्वलितेन्द्रनीलम् नीलातपत्रकुसुमादिसुगन्धभूषम् देवं भजे रविसुतं प्रणतोऽस्मि नित्यम्। ॐ नमो भगवते शनैश्चराय मन्दगतये सूर्यपुत्राय महाकालाग्निसदृशाय कृशदेहाय गृध्रासनाय नीलरूपाय चतुर्भुजाय त्रिनेत्राय नीलाम्बरधराय नीलमालाविभूषिताय धनुराकारमण्डले प्रतिष्ठिताय काश्यप गोत्रात्मजाय माणिक्यमुक्ताभरणाय छायापुत्राय सकलमहारौद्राय सकलजगद्भयङ्कराय पंगुपादाय क्रूररूपाय देवासुरभयङ्कराय सौरये कृष्णवर्णाय स्थूलरोमाय अधोमुखाय नीलभद्रासनाय नीलवर्णरथारूढाय त्रिशूलधराय सर्वजनभयङ्कराय मन्दाय दंशं नं मं हुं रक्ष रक्ष मम शत्रून् नाशय नाशय सर्वपीडानाशय नाशय विषमस्थ शनैश्चरान् सुप्रीणय सुप्रीणय सर्वज्वरान् शमय शमय समस्तव्याधीन् मोचय मोचय मां रक्ष रक्ष समस्तदुष्टग्रहान् भक्षय भक्षय भ्रामय भ्रामय त्रासय त्रासय बन्धय बन्धय उन्मादयोन्मादय दीपय दीपय तापय तापय सर्वविघ्नान् छिन्धि छिन्धि डाकिनी साकिनी भूतवेताल यक्षरक्षो गन्धर्वग्रहान् ग्रासय ग्रासय भक्षय भक्षय दह दह पच पच हन हन विदारय विदारय। ॐ शं नं मं ह्रां फं हुं शनैश्चराय नीलाभ्रवर्णाय नीलमेखलये सौरये नमः। शनैश्चराय नमः। अथ श्री राहु स्तोत्र। ॐ अस्य श्री राहुस्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुपच्छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे जपे विनियोगः। काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजङ्गे सस्तीक्ष्णदंष्ट्रः क्रूरकर्माग्रहाधिपः। द्वादशैतानि नामानि नित्यं यो नियतः पठेत् जप्त्वा तु प्रतिमां रम्यां शीसजां माशसुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दूर्वाण्याज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावद् अष्टोत्तरं शतं हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम् सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहो करालवदनं रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिन्वरदायक
गरलातिगरालास्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरतिप्रसन्नाः राहवे नमः। अथ केतु स्तोत्रम्। ओम अस्य श्री केतुस्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुपच्छन्दः केतुर्देवता केतुप्रसाद सिद्ध्यर्थे जपे विनियोगः। गौतम उवाच मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्र विशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्याद् गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूरः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रम् केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुख्यधान्ये विलिखेत् षट्कोणं मण्डलं शुभं पद्मष्टदलं तत्र विलिखेच्च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। केतवे नमः। अथ नवग्रह कवचम्। ब्रह्मोवाच शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद् यस्तु भक्त्या स प्रयतः सुधीः स चिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रम्
धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बाह्वपत्या जीववत्सा कवचस्य प्रसादतः। श्री नवग्रह देवार्पणमस्तु।